हरि ॐ सहस्रशीरिका पुरुषा सहस्राक्षा सहस्रपात स भूमिगुं सपृत्वा तिष्ठदशाङ्गुलं पुरुषवेदगुं सर्वजदभूतं यजच भावयम् उतामृतत्वशेषानो जधन्येनातिरोहति एतावानस्य महिमा तु जया शपुरुकः पादु अस्य विश्वाभूतानि त्रिपादश्यामृतं दिवि त्रिपादु दैत्यपुरुकः पादु अस्या भवत् पुनः ततो विश्वङ्गवयक्रमात् सनासनि अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अतरिचय तत्पश्चाद् भूमिमतो पुर तस्माद् जज्जात सर्वभूत संवृतं प्रगदाज्यं पशुस्तांशक्रे वायव्यानारण्यग्राम्याश्च तस्माद् जज्जात सर्वभूतारि च सामानि जज्जिरे छन्दागुंसि जज्जिरे तस्मादजूस तस्मादजायत तस्मादस्वा अजायन्त चेकेचो भयादत गार्वो हज्जिरे तस्माजाता अजावयतं मृगन् प्रोक्षन् पुरुषं जातमग्रत तेन देवा अजयन्त साध्यारिकयश्च सत्पुरुषं यदधूकतिधाय कल्पयन् मुखं किम् अस्यासीत किं बाहु किमूरुपादा उच्यते ब्राह्मणो अस्य मुखमासीद् बाहुराजन्नः कृत उरु तदा स जदा स वैश्वापदभ्यां गुं शूद्रो अजायत चन्द्रमा मनसो जात दक्षो सूर्यो अजायत श्रुताद्वायुश्च प्राणश्च मुखादग्निरजायत ॐ नाभ्या आसीदन्तरिक्षगुं शिष्णौ द्यौः संवर्तता पदभ्यां भूमिर्दिशा श्रुता तथा लोकान् अकल्पयन् यत्पुरुषेण हविका देवा जदवतन्वत वसन्तो वस्यासिदास्म गृह्म इदमसरदवि सप्त्यासन्न प्रय सप्त समिदा कृता देवा जद जनतनवान अब्धन् परुकं पशुं जजेन जजमयजन्त देवा स्थानि धर्माणि प्रथमान्यासन् तेनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवा।